श्रीविष्णोर्दिव्यस्थलस्तोत्रम्। अर्जुन उवाच क्षेत्रेषु येषु येषु त्वं चिन्तनीयो मयाच्युत चेतसः प्रणिधानार्थं तन्ममाख्यातुमर्हसि। यत्र यत्र च यन्नाम प्रीतये भवतस्तुतौ प्रसादसुमुखो नाथ तन्ममाशेषतो वद। भगवानुवाच सर्वगः सर्वभूतोऽहं न हि किञ्चिन्मया विना चराचरे जगत्यस्मिन् विद्यते कुरु सत्तम। तथापि येषु स्थानेषु चिन्तनीयोऽहमर्जुन स्तोतव्यो नामभिर्यैश्च श्रूयतां तद्वदामि ते। करे पुण्डरीकाक्षं गयायां च गदाधरो लोकदण्डे तथा विष्णुं स्तुवन्तरति दुष्कृतो राघवं चित्रकूटे तु प्रभासे दैत्यसूदनो वृन्दावने च गोविन्दं मां स्तुवन् पुण्यभाग् भवेत्। जयं जयन्त्यां तद्वच्च जयन्तम् अस्तिनापुरे वरागं कर्धमाणे तु काश्मीरे चक्रपाणिनो जनार्दनं च कुब्जराम्रे मथुरायां च केशवम् कुब्जके श्रीधरं तद्वत् गङ्गाद्वारे सुरोत्तमो सालग्रामे मगायोगिं हरिं गोवर्धनाचले पिण्डारके चतुर्भागुं शङ्खोद्धारे च शङ्खिनो वामनं तु कुरुक्षेत्रे यमुनायां त्रिविक्रमो विश्वेश्वरं तथा शोणे कपिलं पूर्वसागरे श्वेतद्वीपपतिं चापि गङ्गासागरसङ्गमे भूधरं देविका नद्यां प्रयागे चैव माधवो नरनारायणाख्यं च तथा बदरिकाश्रमे समुद्रे दक्षिणे स्तव्यं पद्मनाभेति फाल्गुन द्वारकायां तथा कृष्णं स्तुवन्तरति दुर्गतिं रामं नाम मगेन्द्राद्रौ महिषीकेशं तथार्बुदे अश्वतीर्थे अयग्रीवं विश्वरूपं हिमाचले नृसिंहं कृतशौचे च पिपासायां द्विजप्रियो नैमिषे यज्ञपुरुषं जम्बूमार्गे तथाच्युतो अनन्तं सैन्धवारण्ये दण्डके सार्ङ्गधारिणम् उत्पलावर्तके शौरिं नर्मदायां श्रियः पतिं दामोदरं रैवतके नन्दायां जलशायिनो सर्वयोगेश्वरं चैव सिन्धुसागरसङ्गमे सख्याद्रौ देवदेवेशं वैकुण्ठं माधदेवने सर्वपापहरं विन्ध्ये चोढ्रेषु पुरुषोत्तमो हृदये चापि कौन्तेय परमात्मानमात्मनगा पटे वटे वैश्रवणं चत्वरे चत्वरे शिवम् पर्वते पर्वते रामं सर्वत्र मधुसूदनम् नरं भूमौ तथा व्योम्नि कौन्तेय गरुडध्वजम् वासुदेवं च सर्वत्र संस्मरित् ज्योतिषाम्पतिम् अर्चयन् प्रणमन् स्तुन्वन् संस्मरेत् च धनञ्जय एते श्वेतानि नामानि नरः पापात् प्रमुच्यते स्थानेष्वेतेषु मन्नामान्येतेषां प्रीणनं नरगा विजानां प्रीणनं कृत्वा स्वर्गलोके विजायते नामान्येतानि कौन्तेय स्थानान्येतानि चात्मवान् जपन् वै पञ्चपञ्चाशत्सन्ध्यं मत्परायणगा त्रीणि जन्मानि यत्पापम् अवस्थात्कृतये कृतो तक्षालयत्यसन्दिग्धं जायते च सतां कुले विकालं वा जपेत् वै तद्दिवारात्रौ च यत्कृतम् तस्मात् विमुच्यते पापात् संस्तुवन् परमो नरगा जप्तान्येतानि कौन्तेय सकृच्छ्रद्धा समन्वितो
मोचयन्ति नरं पापात् यत्तत्रैव दिने कृतं धन्यं यशस्यमायुष्कं जयं कुरु कुलोद्वग ग्रहानुकूलतां चैव करोत्याशु न संशयगा उपासितो मत्परमगा स्थानेष्वेतेषु मानवगा कृतायतनवासश्च प्राप्नोत्यभिमतं फलो उत्क्रान्तिरप्यशेषेषु स्थानेष्वेतेषु शस्यते अन्यस्थानान् शतगुणम् एतेष्वनशनादिकम् यस्तु मत्परमः कालं करोत्येतेषु मानवगा देवानामपि पूज्योऽसौ मम लोके महीयते स्थानैष्वदैदेषु च ये वसन्ति सम्पूजयन्ते मम सर्वलालम् तदेकचान्ते त्रिदिवं प्रयान्ति नाकं च लोकं समवाप्नुवन्ति तस्य श्रीनारायणहृदयस्तोत्रमन्त्रस्य भार्गवऋषिः अनुष्टुप् छन्दः श्रीलक्ष्मीनारायणो देवता ॐ बीजं नमः शक्तिः नारायणायेति कीलकं श्रीलक्ष्मीनारायणप्रीत्यर्थे जपे विनियोगः नारायणः परं ज्योतिरिति अङ्गुष्ठाभ्यां नमः नारायण परं ब्रह्मेति तर्जनीभ्यां नमः नारायणः परो देव इति मध्यमाभ्यां नमः नारायणः परं धामेति अनामिकाभ्यां नमः नारायणः परो धर्म इति कनिष्ठिकाभ्यां नमः विश्वं नारायण इति करदलकरपृष्ठाभ्यां नमः नारायणः परं ज्योतिरिति हृदयाय नमः नारायणः परं ब्रह्मेति शिरसे स्वाहा नारायणः परो देव इति शिखायै वौषट् नारायणः परं धामेति कवचाय खुम् नारायणः परो धर्म इति नेत्राभ्यां वौषट् विश्वं नारायण इति अस्त्राय पट् ॐ ऐन्द्रादिदशदिशं ॐ नमः सुदर्शनाय सहस्राराय हुं पट् भद्रामि नमश्चक्राय स्वाहा इति प्रतिदिशं योज्यम् अथ ध्यानम् उद्यदादित्यसङ्काशं पीतवासं चतुर्भुजं शङ्खचक्रगदापाणिं ध्यायेल्लक्ष्मीपतिं हरिं त्रैलोक्याधारचक्रं तदुपरि कमठं तत्र चानन्तभोगी तन्मध्ये भूमिपद्माङ्कुशशिखरधलं कर्णिकाभूतमेरुं तत्रस्थं शान्तमूर्तिं मणिमयमकुटं कुण्डलोद्भासिताङ्गं लक्ष्मीनारायणाख्यं सरसिजनयनं सन्ततं चिन्तयामि ॐ नारायणः परं ज्योतिरात्मा नारायणः परः नारायणः परं ब्रह्म नारायण नमोऽस्तु ते नारायणः परो देवो धाता नारायणः परः नारायणः परो धाता नारायण नमोऽस्तु ते नारायणः परं धाम ध्यानं नारायणः परः नारायणः परो धर्मो नारायण नमोऽस्तु ते नारायणः परो देवो विद्या नारायणः परः विश्वं नारायणः साक्षात् नारायण नमोऽस्तु ते नारायणात् विधिर्जातो जातो नारायणात् भवः जातो नारायणादिन्द्रो नारायण नमोऽस्तु ते रविर्नारायणस्तेजः चन्द्रो नारायणो महः वह्निर्नारायणः साक्षात् नारायण नमोऽस्तु ते नारायण उपास्य स्यात् गुरुर्नारायणः परः नारायणः परो बोधो नारायण नमोऽस्तु ते नारायणः फलं मुख्यं सिद्धिर्नारायणः सुखम् हरिर्नारायणः शुद्धिः नारायण नमोऽस्तु ते निगमावेदितानन्तकल्याणगुणवारिधे नारायण नमस्तेऽस्तु नरकार्णवतारक
जन्म मृत्यु जरा व्याधि पारतन्त्यादिभिः सदा दोषैरस्पृष्टरूपाय नारायण नमोऽस्तु ते वेदशास्त्रार्थविज्ञानसाध्यभक्त्येकगोचर नारायण नमस्तेऽस्तु मामुद्धर भवार्णवात् नित्यानन्दमगोधार परात्पर जगत्पते नारायण नमस्तेऽस्तु मोक्षसाम्राज्यदायिने आब्रह्मस्तम्भपर्यन्तमखिलात्ममगाश्रय सर्वभूतात्मभूतात्मन्नारायण नमोऽस्तु ते पालिताशेषलोकाय पुण्यश्रवणकीर्तन नारायण नमस्तेऽस्तु प्रलयोदकशायिने निरस्तसर्वदोषाय भक्त्यादिगुणदायिने नारायण नमस्तेऽस्तु त्वां विना नयि मे गतिः धर्मार्थकाममोक्षाख्य पुरुषार्थप्रदायिने नारायण नमस्तेऽस्तु पुनस्तेऽस्तु नमो नमः नारायण त्वमेवासि दगराख्ये कृतिस्थितिः प्रेरिता प्रेर्यमाणानां त्वया प्रेरितमानसः त्वदाज्ञां शिरसा कृत्वा भजामि जनपावनं नानोपासनमार्गाणां भवकृद्भावबोधकः भावार्थकृद्भवातीतो भवसौख्यप्रदो मम त्वन्मायामोहितं विश्वं त्वयैव परिकल्पितं त्वदधिष्ठानमात्रेण सा वै सर्वार्थकारिणी त्वमेव तां पुरस्कृत्य मम कामान् समर्थय न मे त्वदन्यस्त्रातास्ति त्वदन्यन्न हि दैवतं त्वदन्यं न हि जानामि पालकं पुण्यवर्धनं यावत् सांसारिको भावो मनस्तो भावनात्मकः तावत् सिद्धिर्भवेत् साध्या सर्वथा सर्वदा विभो पापिनामहमेवाग्रो दयालूनां त्वमग्रणीगे दयनीयो मदन्योऽस्ति तव कोऽत्र जगत्त्रये त्वयागं नैव सृष्टश्चेत् न स्यात् तव दयालुता आमयो वा न सृष्टश्चेत् औषधस्य वृथोदयः पापसङ्गपरिश्रान्तः पापात्मा पापरूपधृक् त्वदन्यः कोऽत्र पापेभ्यस्त्रातास्ति जगतीतले त्वमेव माता च पिता त्वमेव बन्धुश्च सखा त्वमेव सेव्यश्च गुरुस्त्वमेव सर्वं मम देव देव प्रार्थनादशकं चैव मूलाष्टकमतः परं यः पठेत् शृणुयान्नित्यं तस्य लक्ष्मीस्थिरा भवेत् नारायणस्य हृदयं सर्वाभीष्टफलप्रदम् लक्ष्मीहृदयकं स्तोत्रं यदि चेत् तद्विना कृतं तत्सर्वं निष्फलं प्रोक्तं लक्ष्मीक्रुध्यति सर्वदा एतत् संकलितं स्तोत्रं सर्वकामफलप्रदं जपेत् संकलितं कृत्वा सर्वाभीष्टमवाप्नुयात् नारायणस्य हृदयम् आदौ जप्त्वा ततः परं लक्ष्मीहृदयकं स्तोत्रं जपेन्नारायणं पुनः पुनर्नारायणं जप्त्वा पुनर्लक्ष्मीनुतिं जपेत् तद्वत् ओमादिकं कुर्यात् एतत् संकलितं शुभम् एवं मध्ये द्विवारेण जपेत् संकलितं तु तत् लक्ष्मी हृदयके स्तोत्रे सर्वमन्यत् प्रकाशितम् सर्वान् कामान् वाप्नोति आधिव्याधिभयम् अरेत् गोप्यमेतत् सदा कुर्यात् न सर्वत्र प्रकाशयेत् इति गुह्यतमं शास्त्रं प्राप्तं ब्रह्मादिभिः पुरा लक्ष्मी हृदय प्रोक्तेन विधिना साधयेत् सुधीः तस्मात् सर्वप्रयत्नेन साधयेत् गोपयेत् सुधीः यत्रैतत् पुस्तकं तिष्ठेत् लक्ष्मीनारायणात्मकं भूतपैशाच वेताल भयं नैव तु सर्वदा भृगुवारे तथा रात्रौ पूजयेत् पुस्तकद्वयम् सर्वथा सर्वदा स्तुत्यं गोपयेत् साधयेत् सुधीः गोपनात् साधनाल्लोके धन्यो भवति तत्त्वतः इति अथर्वणस्य उत्तरभागे श्रीनारायणहृदयस्तोत्रं सम्पूर्णम्।
ரொம்ப அற்புதமானது. பல பேர் அறியா ஸ்தோத்திரம் என்ற தினம் கேட்டால் 1000 ஏகாதசியில் விரதம் இருந்த பலனை பெறலாம் என்பதோடு பல பேருக்கு பகிருங்கள், அவர்களும் பயனட்டும். நாளைக்கு சந்திக்கலாம். ஜெய் ஜெய்சங்கர, ஹர சங்கர, மகாபிரிவா போற்றி.